स्वामी साईनाथाय शिरडिक्षेत्रवासाय मामकाभीष्टदाय महितमङ्गलम् लोकनाथाय भक्तलोकसंरक्षकाय नागलोकसूर्याय नव्यमङ्गलम् भक्तवृन्दवन्दिताय ब्रह्मस्वरूपाय मुक्तिमार्गबोधकाय पूज्यमङ्गलम् सत्यतत्त्वबोधकाय साधुवेशाय ते नित्यमङ्गलदायकाय नित्यमङ्गलम् स्वामी साईनाथाय शिरडिक्षेत्रवासाय मामकाभीष्टदाय महितमङ्गलम् स्वामी महितमङ्गलम् साई महितमङ्गलम् त्र्यकान्ताय कल्याणनिधेश्रिणां त्रिवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। हर नमः पार्वतीपते हर हर महादेव। वेंकटरमण गोविंद गो